पूर्वं वयं करणीमूलस्य स्पष्टार्थं दृष्टवन्तः। तस्य उदाहरणानि पश्यामः। पूर्वं तु उदाहरणमस्ति वर्गे यत्र करण्यो दन्तैर्सिद्धैर्गजैर्मिताविदमन् रूपैर्दशभिरूपेता किं मूलं ब्रूहि तस्य स्यात्। अत्र वर्गे यत्र करण्यः दन्तैः सिद्धैः चतुर्विंशतिः गजैः अष्टभिर्मिताः विद्वन् रूपैर्दशभिरूपेता दशभिर्रूपैः उपेताः। तस्य किं मूलं स्यात् इति ब्रूहि। इत्यत्र रूपकृतिः 100 अस्माद् किमपि द्वयं निष्कास्यते चेत् मूलं नैव सम्भवति। अतः एषः वर्गः असत्। अत्र वा नाम करणी अत्र दन्तगजमितयोः योगं कृत्वा करणे द्विसप्ततिः लभ्यते। तेनापि मूलं न सम्भवति। तद् मूलं कृत्वा यद् लभ्यते तदपि असत् अस्ति। अतः एषः वर्गः असत्। अतः अत्र यावत् सङ्कलितमस्ति तस्य सङ्कलितमूले यावत् करण्यः अपास्य मूलं न सम्भवति। अतः एषः वर्गः असत्। अनन्तरं द्वितीयम् उदाहरणमस्ति, तत् पश्यामः। वर्गे यत्र करण्यो स्थितिविश्वहुताशनैश्चतुर्गुणितैः तुल्याः दशरूपाढ्यास्तत्र कृतौ किं फलं ब्रूहि। इत्यत्र वर्गे यत्र करण्यः दन्तैः वर्गे यत्र करण्यः तिथि विश्वहुताशनाः या भवन्ति ते सर्वेपि चतुर्गुणिताः। नाम 15 अपि चतुर्भिर्गुणितं 6। विश्व नाम 13 चतुर्भिर्गुणितं हुताशनो नाम अगलिरे त्रयः गणयः चतुर्गुणाः 12। तुल्याः दशरूपाढ्याः नः रूपैर्दशभिः आढ्याः किं मूलं ब्रूहि तस्य स्यात्। तस्य किं मूलं स्यात् इति ब्रूहि। इत्यत्र रूपकृतिः 100 अस्माद् इदं मूल करणे द्वयम् अपास्य। अस्य मूलं तच्च रूपैर्ऊनैतं द्वाभ्यां वक्तुम् 8 द्वयञ्च इति मूलकरणे लभ्यते। परं किं भवति विपया चतुर्गुणया योः मूलकरणयोः अपवर्तः न भवति। अतः इदं करणे द्वयं निष्कासनीयम् असत्। अतः पुनः किञ्चित् नियमेन
योगादिकं कृत्वापि यद् मूलं लभ्यते तदप्यसत्। एवं प्रश्नामि उदाहरणद्वयं दृष्टं। ततः ग्रीमपर्यायस्य 850 तथा 44 इति द्रक्ष्यामः। नमो नमः।